ॐ ऋणहर्त्रे नमः ॐ ऋणमोचनाय नमः ॐ ऋणभञ्जनाय नमः ॐ ऋणदावानलाय नमः ॐ ऋणविदारणाय नमः ॐ ऋणान्तकाय नमः ॐ ऋणभेदनाय नमः ॐ ऋणपाशविमोचनाय नमः ॐ ऋणदारिद्र्यनाशकाय नमः ॐ ॐणसंभारकाय नमः ॐ ऋणमुक्तिदाय नमः ॐ ऋणविमर्दनाय नमः ऋणशोकहारिणे नमः ॐणच्युतिकराय नमः ऋणत्रयविमोचकाय नमः ऋणपञ्चविमोचकाय नमः ऋणग्रस्तसमाश्वासाय नमः ॐ वृणिनाम् सुहृदे नमः ॐ वृणिनाम् भयापहाय नमः ॐ वृणिनाम् रक्षाकराय नमः ऋणसागरतारणाय नमः ॐ ऋणदुःखभञ्जनकारकाय नमः ॐ ऋणप्रहर्त्रे नमः ॐ ॐणविध्वंसिने नमः ॐ ॐणनियामकाय नमः ॐ ऋणनियन्त्रकाय नमः ॐ ॐणिनाम् अभयप्रदाय नमः ॐ ॐणिनाम् काराबन्धमोक्षदाय नमः ॐ ॐणकाननच्छेत्रे नमः ॐ ॐणमोचनार्थम् पूजिताय नमः ॐ मृणिभिः प्रभूजिदाय नमः ॐ मृणापहारकाय नमः ॐ कामदाय मणये नमः ॐ पितृऋणमोचकाय नमः ॐ देवऋणमोचकाय नमः ॐषिर्णमोचकाय नमः ॐ भूतऋणमोचकाय नमः ॐ मनुष्यऋणमोचकाय नमः ॐ बन्धुर्णमोचकाय नमः ॐ गृहऋणमोचकाय नमः हनरणमोचकाय नमः ॐ कार्शिकरणमोचकाय नमः ॐ पठनरणमोचकाय नमः ॐ वृत्तिरणमोचकाय नमः ॐ चिकित्सा रणमोचकाय नमः ॐ वाणिज्यरणमोचकाय नमः ॐ सर्वमोचकाय नमः ॐ सिन्दूरवर्णाय रणहर्तृगणपतये नमः ॐ द्विभुजाय रणहर्तृगणपतये नमः ॐ पद्मदले निविष्टाय रणहर्तृगणपतये नमः ॐ ब्रह्मादिदेवैः परिसेव्यमानाय रणहर्तृगणपतये नमः ॐ सिद्धैर्युताय रणहर्तृगणपतये नमः ॐ पार्वतीपुत्राय रणहर्तृगणपतये नमः ॐ सुमुखाय रणहर्तृगणपतये नमः ॐमेकदन्ताय रणहर्तृगणपतये नमः ॐ कपिलाय णहर्तृगणपतये नमः ॐ गजकर्णकाय रणहर्तृगणपतये नमः ॐ लम्बोदराय रणहर्तृगणपतये नमः ॐ विकटाय रणहर्तृगणपतये नमः ॐ विघ्नराजाय रणहर्तृगणपतये नमः ॐ विनायकाय रणहर्तृगणपतये नमः ॐ धूम्रकेतवे रणहर्तृगणपतये नमः ॐ गणाध्यक्षाय रणहर्तृगणपतये नमः ॐ भालचन्द्राय णहर्तृगणपतये नमः ॐ गजाननाय रणहर्तृगणपतये नमः ॐ निर्विघ्नरूपाय रणहर्तृगणपतये नमः ॐ विनायकाय रणहर्तृगणपतये नमः ॐ वीराय रणहर्तृगणपतये नमः ॐ शूराय रणहर्तृगणपतये नमः ॐ वरदाय रणहर्तृगणपतये नमः ॐ हस्तिमुखाय रणहर्तृगणपतये नमः